ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमस्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसाधनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितै यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो हरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्ददातु। ॐ शान्तिः शान्तिः शान्तिः। अधात पञ्चाङ्गरुद्राणान्यासपूर्वकं च होमार्चनाभिषेकविधिं व्याख्यास्यामः। हरिः ॐ। ओङ्कारमन्तसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओङ्काराय नमो नमः। नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढनकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ नमस्ते रुद्रमन्यव उतोतैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। यात इषः शिवतमा शिवं बभूवते धनुः शिवाशरव्याय तव तया नो रुद्रमृडया। ॐ नमो भगवते रुद्राय। ॐ पूर्वाङ्गरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ निधनपतये नमः। निधनपदान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। सर्वाय नमः। सर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वलाय नमः। ज्वललिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतत्सोमस्य सूर्यस्य सर्वलिङ्गग्रस्थापयति पाणिमन्त्रं पवित्रम्। ॐ नमो भगवते रुद्राय। ॐ दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे शिखाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ सिं अपयुतुमृत्युरमृतन्न आगन् वैवस्वतो नो अभयं कृणोतु। भरणं वनस्पतेरिवाविनश्यतागुं रयिः सचतान्नस्य श्रीपतिः। ॐ नमो भगवते रुद्राय। सिं ॐ पश्चिमाङ्गरुद्राय नमः। वाहनं वृषभो यस्य वासुकी कण्ठभूषणं वामे शक्तिधरं वन्दे वकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ वां प्राणानां ग्रन्थिरचुरुद्रो मा विशान्तकः तेनान्नेन आप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ॐ नमो भगवते रुद्राय। वां ॐ उत्तराय रुद्राय नमः। उत्तराङ्गरुद्राय नमः। यत्र कुत्र स्थितं देवं सर्वव्यापिनमीश्वरं यल्लिङ्गं पूजये नित्यं यकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। ॐ नमो भगवते रुद्राय। ऊर्ध्वाङ्गरुद्राय नमः।
ॐ भूर्भुवस्सुवः ॐ नं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात्। संवर्ताग्नितटिप्रदीप्तकनकप्रस्पर्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुद्दितिलोलपिङ्गलजटाभारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः। ॐ नमो भगवते रुद्राय। ॐ पूर्वमुखाय नमः। ॐ भूर्भुवस्सुवः ॐ मं अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्धरूपेभ्यः। कालाभ्रभ्रपराञ्जनद्युतिनिवं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणिप्रोद्गीर्णदंश्राङ्कुरं सर्पप्रोतकपालसुक्तिसकलौ व्याकीर्णसच्चेखरं वन्दे दक्षिणमीश्वरस्य कुटिलभ्रूभङ्गरौद्रं मुखम्। ॐ नमो भगवते रुद्राय। मम ॐ दक्षिणमुखाय नमः। ॐ भूर्भुवस्सुवः ॐ शिं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनातिभवे भवस्वमां भवोद्भवाय नमः। प्रालेयाचलमिन्दुकुन्दधवलं गोक्षीरपेणप्रभं भस्माभ्यक्तमनङ्गदेहदहनज्वालावलीलोचनं ब्रह्मेन्द्रादिमरुद्गणैस्तुतिपदैरभ्यच्युतं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम्। ॐ नमो भगवते रुद्राय। सिं ॐ पश्चिममुखाय नमः। ॐ भूर्भुवस्सुवः ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः खलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतधमनाय नमो मनोन्मनाय नमः। गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणलसत्संसक्तकरुणोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम्। ॐ नमो भगवते रुद्राय। वां ॐ उत्तरमुखाय नमः। ॐ भूर्भुवस्सुवः ॐ यं ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। व्यक्ताव्यक्तगुणेतरं परतरं षट्त्रिंशतत्वात्मकं तस्मादुत्तमतत्त्वमक्षरमिति ध्येयं सदा योगिभिः। ओङ्कारादिसमस्त्रमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं शान्तं पञ्चममीश्वरस्य वदनं खव्यापि तेजोमयम्। ॐ नमो भगवते रुद्राय। यं ॐ ऊर्ध्वमुखाय नमः। पूर्वे पशुपतिः पातु दक्षिणे पातु शङ्करः पश्चिमे पातु विश्वेशो नीलकण्ठस्तदोत्तरे ऐशान्यां पातु मां शर्वो ह्याग्नेय्यां पार्वतीपतिः नैऋत्यां पातु मां रुद्रो वायुव्यान्नीललोहितः ऊर्ध्वे त्रिलोचनः पातु अधरायां महेश्वरः एताभ्यो दशदिग्भ्यस्तु सर्वतः पातु शङ्करः नारुद्रो रुद्रमर्चयेत् न्यासपूर्वकञ्चपहोमार्चनाभिषेकविधिं व्याख्यास्यामः। या ते रुद्रशिवातनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिशाकसीः शिखायै नमः। अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि तेषाघुं सहस्रयोजने वदन्वानि तन्मसि शिरसे नमः। सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषाघुं सहस्रयोजने वदन्वानि तन्मसि ललाटाय नमः। अगुंसस्सुषिषद्वसुरन्तरिक्षसद्दोता वेदिषदतिधुर्धुरो नसतु नुसद्वरसदुषसब्जोमसदब्जा गोजारुतजा अद्रिजारुतं बृहतु भ्रुवोर्मध्याय नमः। त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव वन्दना मृत्योर्मुक्षीयमामृतातु नेत्राभ्यां नमः।
नमस्रुत्याय च पत्याय च नमः काट्याय च नेप्याय च नमः सोऽध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च कर्णाभ्यां नमः मानस्तोके तनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते नासिकाभ्यां नमः अवतत्यदनुस्त्वगुं सहस्राक्षसितेषुधे निषेर्यशल्याणां मुखा शिवो नः सुमना भव मुखाय नमः नीलग्रीवास्थितिकण्ठाः सर्वा अधः क्षमाचराः तेषागुं सहस्रयोजने वधन्वानि तन्मसि कण्ठाय नमः नीलग्रीवासितिकण्ठादिवगुं रुद्रा उपसृताः तेषागुं सहस्रयोजने वधन्वानि तन्मसि उपकण्ठाय नमः नमस्ते अस्त्वायुधाय नातताय दृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने बाहुभ्यां नमः या ते हेतिर्मीडिष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजाम् उपबाहुभ्यां नमः परिनो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरा मगवद्यस्तनुष्वमीड्वस्तोकाय तनयाय मृडया मणिबन्धाभ्यां नमः ये तीर्दानि प्रसरन्ति शुकावन्तो निषङ्घिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि हस्ताभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः अङ्गुष्ठाभ्य नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः तज्जनेभ्यः नमः अघोरेभ्योदघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्धरूपेभ्यः मध्यमाभ्यां नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् अनामिकाभ्यां नमः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो कनिष्ठिकाभ्यां नमः नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतय उमापतये पशुपतये नमो नमः करतलकरपृष्ठाभ्यां नमः नमो वक्खिरिकेभ्यो देवानागुं हृदयेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः कक्षाभ्यां नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमः पार्श्वाभ्यां नमः विज्यं धनुःकपर्धिनो विशल्यो बाणवागुम् उत अनेसन्नस्येशव आभुरस्य निसङ्घतिः जठराय नमः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदा धारपृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेम नाभ्यै नमः मीडुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागैः कट्यै नमः ये भूतानामधिपतयो विशिकासक्कवर्धिनः तेषागुं सहस्रयोजने वधन्वानि तन्मसि गुह्याय नमः ये अन्नेषु व्यध्यन्ति पात्रेषु पिबतो जनानो तेषागुं सहस्रयोजने वधन्वानि तन्मसि अण्डाभ्यां नमः सचिराजातवेदा अक्षरं परमं पदं वेदानागुं शिरवुत्तमं जातवेदसे शिरसि माता ब्रह्मभूर्भुवस्सुवरो अपानाय नमः मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधेऽप्यतरं मोतमातरं प्रियामानस्तनुवो रुद्धरीरिषः ऊरुभ्यां नमः
एष ते रुद्रभागस्तञ्जुजस्व तेनावसेन परो मूजवतो ते ह्यवतत धन्वा पिनाकहस्तकृत्तिवासाः जानुभ्या नमः सगुं सृष्टस्य सोमपा बाहुषद्योर्ध्वधन्वा प्रतिहिताभिरस्ताः बृहस्पते परिधीया रथेन रक्षोहामित्रागुम् अपबाधमानः जङ्गाभ्या नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यतो सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु गुल्पाभ्यां नमः ये पदां पतिरक्षय ऐलवृता यव्युदः तेषागुं सहस्रयोजनेव धन्वानि तन्मसि पादाभ्यां नमः अध्यवोचतदिवक्ता प्रथमो दैव्यो विशगो अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यादु धान्यः कवचाय नमः नमो बिल्मिने च कवचिने च नमः श्रुताय शुश्रुतसेनाय च उपकवचाय नमः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः नेत्रत्रयाय वौषटो प्रमुञ्च दन्भनस्त्वमुभयोरात्नियोर्ध्यां याश्च ते हस्तैषवपराता भगवो वप अस्त्राय भटो ययेतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्तिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि इति दिग्बन्धः। ॐ नमो भगवते रुद्रायेति नमस्कारान्यसेतु। ॐ मूर्ध्यै नमः नं नासिकायै नमः मों ललाटाय नमः भं मुखाय नमः गं कण्ठाय नमः वं हृदयाय नमः तें दक्षिणहस्ताय नमः रुं वामहस्ताय नमः द्रां नाभ्यै नमः यं पादाभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः पादाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ऊरुभ्यां नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः हृदयाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् मुखाय नमः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो मूर्ध्यै नमः अस्य श्रीहंसगायत्री स्तोत्रमहामन्त्रस्य आत्मा ऋषिः परमात्मा देवता अव्यक्तगायत्री छन्दः हंसगायत्री प्रसादसिद्ध्यद्दे हंसगायत्री जपे विनियोगः हंसाम् अङ्गुष्ठाभ्यो नमः हंसीं तज्जनेभ्यो नमः हंसों मध्यमाभ्यो नमः हंसैम् अनामिकाभ्यो नमः हंसौं कनिष्ठिकाभ्यो नमः हंसः करतलकरपृष्ठाभ्यो नमः हंसां हृदयाय नमः हंसीं शिरसे स्वाहा हंसों शिखायै वषटु हंसैं कवचाय हुं हंसौं नेत्रत्रयाय वौषटु हंसः अस्त्राय पटु ॐ भूर्भुवस्सुवरोमिति दिग्बन्धः गमागमस्थं गमनादिशून्यं चिद्रूपदीपं तिमिरापहारं पश्यामि ते सर्वजनान्तरस्थं नमामि हंसं परमात्मरूपं देहो देवालयप्रोक्तो जीवो देवः सनातनः त्यजेदज्ञाननिर्माल्यं सोऽहं भावेन पूजयेतु हंसः परमहंसः सोऽहं हंसः सोऽहं हंसः हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् हंसाय विद्महे परमहंसाय धीमहि
तन्नो हंस प्रचोदयात्। हंस हंसेति यो ब्रूयाद्धंसो नाम सदाशिवः। एवन्यासविधिं कृत्वा ततः सम्पुटमारभेत्। ॐ भूर्भुवस्सुवः ॐ त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सूरमिन्द्रम् उवेनुचक्रं पुरहूतमिन्द्रगुस्वस्ति नो भगवादात्विन्द्रः। ॐ नमो भगवते रुद्राय। ॐ पूर्वदिग्भागे इन्द्राय नमः। ॐ भूर्भुवस्सुवः ॐ नं त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयाशिश्रेष्ठाः। यजिष्ठो वह्नितमसोऽसि चानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मतु। ॐ नमो भगवते रुद्राय। नम ॐ आग्नेयदिग्भागे अग्नये नमः। ॐ भूर्भुवस्सुवः ॐ सुगन्धः पन्थामभयं कृणोतु। यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषा यजाम। ॐ नमो भगवते रुद्राय। ॐ दक्षिणदिग्भागे यमाय नमः। ॐ भूर्भुवस्सुवः ॐ भं असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषी अन्यमस्मदिच्च सातयित्या नमो देवि निरृते तुभ्यमस्तु। ॐ नमो भगवते रुद्राय। भं ॐ निरृतदिग्भागे निरृतये नमः। ॐ भूर्भुवस्सुवः ॐ गं तत्त्वायामि ब्रह्मणा बन्धमानस्तदा आस्ते यजमानो हविर्भिः अहेडमानो वरुणेह बोद्धुरुसगुं समान आयुप्रमोषीः। ॐ नमो भगवते रुद्राय। गं ॐ पश्चिमदिग्भागे वरुणाय नमः। ॐ भूर्भुवस्सुवः ॐ वं आनो नियुद्भिस्थितनेभिरध्वरं सहस्रणेभिरुपयाहि यज्ञं वायो अस्मिन् हविषि मादयस्व यूयं पात स्वस्तिभिः सदा नः। ॐ नमो भगवते रुद्राय। वं ॐ वायवदिग्भागे वायवे नमः। ॐ भूर्भुवस्सुवः ॐ तें वयगुं सोमौ व्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो असीमहि इन्द्राणी देवी सुभगा सुपत्नी। ॐ नमो भगवते रुद्राय। तें ॐ उत्तरदिग्भागे कुबेराय नमः। ॐ भूर्भुवस्सुवः ॐ रुं तमीशा आनञ्जगतस्तस्तु सस्पतिं धियं जिन्वमवसे होमये वयं पूषाणो यदा वेदसमृद्धिं यदा वेदसामसद्धृते रक्षिता पायुरदब्धस्वस्तये रक्षिता पायुरदब्धस्वस्तये। ॐ नमो भगवते रुद्राय। ॐ ईशानदिग्भागे ईशानाय नमः। ॐ भूर्भुवस्सुवः ॐ द्राम् अस्मे रुद्रामेहना पर्वतासो वृत्रहत्ये बरहूतौ सजोषाः यस्यंसते स्तुवते धायि इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः। यस्संसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः। ॐ नमो भगवते रुद्राय। द्राम् ॐ ऊर्ध्वदिग्भागे आकाशाय नमः। ॐ भूर्भुवस्सुवः ॐ यं स्योना पृथिविभवान् वृक्षरा निवेशनीं यच्चानः शर्मसप्रदाः। ॐ नमो भगवते रुद्राय। यं ॐ अधोदिग्भागे पृथिव्यै नमः। ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सूरमिन्द्रम् उवेनुचक्रं पुरहूतमिन्द्रगुस्वस्ति नो मघवादात्विन्द्रः। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमो भगवते रुद्राय। ॐ पूर्वदिग्भागे ललाटस्थाने इन्द्राय नमः। ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च
त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयासि चेष्टाः यजिष्ठो वह्नितमसोऽचानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मतु नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय नम ॐ आग्नेयदिग्भागे नेत्रस्थाने अग्नये नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च सुगन्नः पन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषा यजामा नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे कर्णस्थाने यमाय नमः ॐ भूर्भुवस्सुवः ॐ भं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषीम् अन्यमस्मदिच्च सात इत्या नमो देवि निवृते तुभ्यमस्तु नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय भं ॐ निरृतदिग्भागे मुखस्थाने निरृतये नमः ॐ भूर्भुवस्सुवः ॐ गं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तत्त्वायामि ब्रह्मणा बन्धमानस्तदा स आस्ते यजमानो हविर्भिः अहेडमानो वरुणेह बोद्धुरुसगुं समान आयुप्रमोषीः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे बाहुस्थाने वरुणाय नमः ॐ भूर्भुवस्सुवः ॐ वं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च आनो नियुद्भिस्यतनेभिरध्वरं सहस्रणेभिरुपयाहि यज्ञं वायो अस्मिन् हविषि माधयस्व यूयं पात स्वस्तिभिः सदा नः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय वं ॐ वायुवदिग्भागे नासिकास्थाने वायवे नमः ॐ भूर्भुवस्सुवः ॐ ते नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च वयगुं सोमवृते तव मनस्तनोषु बिभ्रतः प्रजावन्तो असीमहि इन्द्राणी देवी सुभगा सुपत्नी नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे जठरस्थाने कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ ऋं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तमीश आनञ्जगतस्तस्तु षष्पतिं धियञ्जिन्वमवसे होमये वयं पोषाणो यदा वेदसामसद्धृदे रक्षिता पायुरदब्धस्वस्तये नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ऋं ॐ ईशानदिग्भागे नाभिस्थाने ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ ध्रां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अस्मे रुद्रामेहना पर्वतासो वृत्रहत्ये परहूतौ शजोषाः यः संसते स्तुवते धाहि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय
द्राम् ॐ ऊर्ध्वदिग्भागे मूर्धस्थाने आकाशाय नमः। ॐ भूर्भुवस्सुवः ॐ यं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च श्योना पृथिविभवा वृक्षरा निवेशनीं यच्छानः शर्म सप्रदाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पादस्थाने पृथिव्यै नमः। ॐ भूर्भुवस्सुवः ॐ अं विभूरसि प्रवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः। ॐ नमो भगवते रुद्राय अं ॐ शिखास्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ आं वह्निरसि हव्यवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः। ॐ नमो भगवते रुद्राय आम् ॐ शिरसि स्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ इं स्वात्रोषि प्रसेता रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः। ॐ नमो भगवते रुद्राय इं ॐ मूर्धिस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ ईं तुदोषि विश्ववेदा रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः। ॐ नमो भगवते रुद्राय ऐं ॐ ललाटस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ उसिकसि कवि रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः। ॐ नमो भगवते रुद्राय ॐ नेत्रस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ अंगारिरसि बम्बारी रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः। ॐ नमो भगवते रुद्राय ॐ कर्णस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ ऋं अवस्युरसितु वस्वान् रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः। ॐ नमो भगवते रुद्राय ऋं ॐ मुखस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ ॐ चन्द्यूरसि मार्जालीयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः। ॐ नमो भगवते रुद्राय ॐ कण्ठस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ ऋं सम्राडसि कृशानो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः। ॐ नमो भगवते रुद्राय ऋं ॐ भूर्भुवस्सुवरों बाहुस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ ऋं परिषद्योषि पवमानो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः। ॐ नमो भगवते रुद्राय ॐ हृदयस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ यें पृथक्वासिनवस्वान् रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः। ॐ नमो भगवते रुद्राय ऐं ॐ नाभिस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ ऐं असमृष्टोऽसि हव्यसूदो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः। ॐ नमो भगवते रुद्राय ऐं ॐ कटिस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ ऋतधामासि सुवज्योति रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः। ॐ नमो भगवते रुद्राय ॐ ऊरुस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ ब्रह्मज्योतिरसि सुवर्धामा रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः। ॐ नमो भगवते रुद्राय ॐ जानुस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ अजो ओस्येकपात् रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः। ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों जङ्गास्थाने रुद्राय नमः।
ॐ भूर्भुवस्सुवः ॐ अहम् अहिरसि बुध्नयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहि गुंसीः। ॐ नमो भगवते रुद्राय अहवों पादस्थाने रुद्राय नमः। त्वगस्तिगतैः सर्वपापैः प्रमुच्यते सर्वभूतेष्वपराजितो भवति। ततो भूतप्रेतपिशाचबद्धब्रह्मराक्षसयक्षयमदूतशाकिनी डाकिनी अग्निसर्पस्वापदशत्रुतस्करज्वराद्युपद्रवजोपघाताः सर्वे ज्वलन्तं पश्यन्तु मां रक्षन्तु यजमानं रक्षन्तु सकुटुम्बानां रक्षन्तु सर्वान् महाजनान् रक्षन्तु। मनोज्योतिर्यशदामाज्यं विच्छिन्नै यज्ञगुं समिमं ददातु। या इष्टा वससो निमुचश्चताः सन्दधामि हविषा घृतेन गुह्याय नमः। अवो ओदग्निः समिधा जनानां प्रतिधेनुमिवायति मुषासं यः वा इव प्रवयामुज्जिहाना प्रभानवस्य स्रतेनाकमच्च नाभ्यै नमः। अग्निर्मूर्धा दिवः ककुत्पतिपृथिव्या अयम् अपागुं रेतागुं सिजिन्वती हृदयाय नमः। मूर्धानं दिवो अरतिं पृथिव्या वै ईश्वानरमृताय जातमग्निं कविगुं सम्राजमतिथिं जनानामासन्नापात्रं जनयन्त देवाः। कण्ठाय नमः। मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजावृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जियन्तं त्वामनुवदन्तु देवाः। मुखाय नमः। जातवेदा यदि वा पावकोऽसि वैश्वानरो यदि वा वैद्युतोऽसि सम्प्रजाभ्यो यजमानाय लोकम् ऊर्जं पुष्ट्यं दददभ्याववस्वां शिरसे नमः। ब्रह्मा आत्मन्वदसृजतां तदकामयतां समात्मना पद्येति आत्मन्नात्मन्यित्यामन्त्रयतां तस्मै दशमगुं हूतप्रत्यशृणोतु। स दशहूतो भवतु दशहूतो ह वै नामैषः तं वा एतं दशहूतगुं सन्तं दशहूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः। आत्मन्नात्मन्यित्यामन्त्रयतां तस्मै सप्तमगुं हूतप्रत्यशृणोतु। स सप्तहूतो भवतु सप्तहूतो ह वै नामैषः तं वा एतगुं सप्तहूतगुं सन्तं सप्तहूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः। आत्मन्नात्मन्यित्यामन्त्रयतां तस्मै षष्ठगुं हूतप्रत्यशृणोतु। स षड्ढूतो भवतु षड्ढूतो ह वै नामैषः तं वा एतगुं षड्ढूतगुं सन्तं षड्ढूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः। आत्मन्नात्मन्यित्यामन्त्रयतां तस्मै पञ्चमगुं हूतप्रत्यशृणोतु। स पञ्चहूतो भवतु पञ्चहूतो ह वै नामैषः तं वा एतं पञ्चहूतगुं सन्तं पञ्चहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः। आत्मन्नात्मन्यित्यामन्त्रयतां तस्मै चतुर्दगुं हूतप्रत्यशृणोतु। स चतुर्हूतो भवतु चतुर्हूतो ह वै नामैषः तं वा एतं चतुर्हूतगुं सन्तं चतुर्हूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः। तमब्रवीत् त्वं वै मे नेदिष्टगुं हूतप्रत्यस्रौषीः त्वयैनानाख्यातार इति तस्मान्नु हैनागुश्चतुर्हूतार इत्याचक्षते। तस्मा आशुश्रूषपुत्रा नागुं हृदयतमः नेदिष्ठो हृदयतमः नेदिष्ठो ब्रह्मणो भवति य एवं वेद आत्मने नमः। येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्त्रायते सप्तहूता तन्मे मनस्शिव सङ्कल्पमस्तु। येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति
यः संहितमनुसयन्ति प्रायणस्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मनीषिणो यज्ञे कृण्वन्ति विदधेषु धीराः यदपूर्वै यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो ददश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरुते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु सुशारदिरस्वानि वयन्मनुष्यान्ने नीयतेभिसुभिर्वाजिन इव हृत्प्रतिष्ठं यदजिरञ्जिविष्टं तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् वृषः सामयजोगुंसि यस्मिन् प्रतिष्ठारदनाभाविवाराः यस्मिग्गश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यदत्र षष्ठं त्रिशतगुं सुवीरैर्यज्ञस्य गुह्यन्नवनाभमाय्यं दश पञ्चत्रिगुंशतैयत्परञ्च तन्मे मनः शिवसङ्कल्पमस्तु यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तदैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु ये नद्यौ पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु ये मनोहृदये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यञ्च प्रमेयञ्च व्यक्ताव्यक्तपरञ्च यतो सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु एकाशदशशतं च सहस्रं चायुतं च नियुतं च प्रयुतं चाद्भुतं च न्यद्भुतं च तन्मे मनः शिवसङ्कल्पमस्तु ये पञ्चादशशतगुं सहस्रमयुतं यद्भुतं च ते अग्निशित्येष्ठकास्तगुं शरीरं तन्मे मनः शिवसङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु यस्त्यैतं धीराः पुनन्ति कवयो ब्रह्माणमेतं त्वा वृणुतुमिन्दुं स्थावरं जङ्गमं द्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव यत्पराश्चैव यत्परं यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरो ब्रह्मा तत्परात् परतो हरिः तत्परात् परतो दीचस्तन्मे मनः शिवसङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यजुस्सामादर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु यो वै देवं महादेवं प्रयतः प्रणवः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते एह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोभिर्जुष्टं दनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु त्रयम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरावासं हिमवद्गिरिकन्यकां नीलकण्ठं त्रिनेत्रं च तन्मे मनः शिवसङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तवुत विश्वतस्पातु सम्बाहुभ्यान्नमति सम्पतत्रैर्द्या वा पृथिवी जनयन् देव एकस्तन्मे मनः शिवसङ्कल्पमस्तु चतुरोद्वेदानदीयीत सर्वशास्त्रमयं विदुः इतिहासपुराणां तन्मे मनः शिवसङ्कल्पमस्तु
मानस्तोके तनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो बधिर्हविष्मन्तो नमसा विधेमते तन्मे मनस्सिव सङ्कल्पमस्तु मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधेप्यतरं मोतमातरं प्रिया मानस्तनुवो रुद्ररीरिषस्तन्मे मनस्सिव सङ्कल्पमस्तु ऋतकुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनस्सिव सङ्कल्पमस्तु कद्रुद्राय प्रचेतसे मीडुष्टमाय तव्यसे ओचेमचन्तमगुं हृदे सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनस्सिव सङ्कल्पमस्तु ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुसो वेन आवह सबुद्ध्या उपमा अस्य विष्ठाः सतश्च योनिमशतश्च विवस्तन्मे मनस्सिव सङ्कल्पमस्तु यप्राणतो निमिषतो महित्वैकयिद्राजा जगतो बभूव यईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनस्सिव सङ्कल्पमस्तु या आत्मदा बलदा यस्य विश्व उपासते पशुतै यस्य देवाः यस्य छायामृतै यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनस्सिव सङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनस्सिव सङ्कल्पमस्तु गन्धद्वारान्तरादर्शा नित्यपुष्टाङ्करीषिणीं ईश्वरीगुं सर्वभूतानां तामियोपह्वये श्रियं तन्मे मनस्सिव सङ्कल्पमस्तु नमकं चमकं चैव पुरुषोक्तं च यद्विदुः महादेवं च तत्तुल्यं तन्मे मनस्सिव सङ्कल्पमस्तु ययुदगुं शिवसङ्कल्पगुं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनस्सिव सङ्कल्पमस्तु ॐ नमो भगवते रुद्राय शिवसङ्कल्पगुं हृदयाय नमः सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपातुं स भुवं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतैयच्च भव्यम् उतामृतत्वशेषाणः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विस्मङ्ग्यक्रामतो शासनानशने अभि तस्माद्विराडजायतां विराजो अधिपूरुषः स जातो अत्यरिच्यतां पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वतां वसन्तो अस्यासीदाज्यं ग्रीष्मयुध्मस्य रद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवायज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तैयज्ञं वरीषि प्रोक्षन्नु पुरुषं जातमग्रतः तेन देवा अयजन्तां साध्या ऋषयश्च ये तस्माद्यज्ञाः सर्वहुतः संवृतं वृषदाज्यं पशुगुस्तागुश्चक्रे वायव्यानो आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञाः सर्वहुतः ऋषः सामानि जज्ञिरे छन्दागुं च जज्ञिरे तस्मात् यजुस्तस्मादजायतां तस्मादस्व अजायन्ताम् एके चोभयादतः गावो हजज्ञिरे तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कथिताभ्यकल्पयन् मुखं किमस्य कौ बाहु कावूरूपाधावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य यद्वैश्यः पद्यागुं शूद्रो अजायतां चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायतां मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायतां नाभ्य आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्ततां
पद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः। ओं नमो भगवते रुद्राय पुरुषोक्तकुं शिरसे स्वाहा। अभ्यः सम्भूतपृथिव्यैर्साच्चां विश्वकर्मणः संवर्तताधीं तस्य त्वस्था विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत ह्य भवति नान्यः पन्था विद्यते यनायां प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा प्रतिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देव असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्यात्तम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणाम्। ओं नमो भगवते रुद्राय उत्तरनारायणगुं शिखायै वषटु आशुस्सिसानो वृषभो न युध्नो घनाघनः क्षोभनर्षर्षणीनां सङ्क्रन्धनो निमिषयेकवीरस्य तगुं सेना अजयः साकमिन्द्रः सङ्क्रन्धनेन निमिषेण जिष्णुना व्युत्कारेण दुश्चवनेन दुष्णुना तदिन्द्रेण जयतसः सहद्वैयुधो नरहिषुहस्तेन वृष्णा सहिषुहस्तैः सनिसङ्गिभिर्वसे सग्स्रष्टा सयुध इन्द्रो गणेन सगुं सृष्टस्य सोपा बाहुषद्योर्ध्वधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोहमित्रागुम् अपबादमानः बृहस्पते परिदीया रथेन रक्षोहामित्रागुम् अपबादमानः प्रपञ्चन् सेना आप्रमृणो युधा जयन्नस्माकमेद्य वितारधानां गोत्रविदं गोविदं वज्रबाहुं जयन्तमज्ञप्रमुणन्तमोजसां यमगुं स जाता अनुवीरयद्वमिन्द्रगुं सखायोऽनुरगुं रबद्धं बलविज्ञायस्तविरप्रवीरः सहस्वान् वाजी सह मानवग्रह अभिवीरो अभिसत्वा सहोजा जैत्रमिन्द्रदमातिष्ठगोवितो अभिगोत्राणि सहसा गाहमानो दायो वीरस्य तमन्युरिन्द्रः दुश्चवनपृतनाषाढयुध्योऽस्माकगुं सेना अवतु प्रयुस्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानाभमिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे यन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं शर्दवुग्रं महामनसा भुवनच्चवानां घोषो देवानां जयतामुदस्तात् अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकय्या इषवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु उद्दर्शयमघवन्नायुधान्यः सत्तनामामकानां महागुंसि उद्वृत्रहन् वाजिनान्युद्रधानां जयतामेतु घोषः उपप्रेतजयता नरस्थिरा वस्सन्तु बाहवः इन्द्रो वस्यर्म यच्चत्वना दृश्या यथा सथा अवसृष्टा परापतशरव्ये ब्रह्मसगुंसितां गच्छामित्रान् प्रविशमैषान् कञ्चनोच्छिषः
मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजा मृदेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव इन्द्रो नस्तत्र वृत्रः विश्वः शर्म यच्छतु असुरा न जयन्तदप्रतिरदस्या प्रतिरदत्तं यदप्रतिरदं द्वितीयो होतान्वाः प्रत्येव तेन यजमानो भ्रातृव्यां जयत्यदो अनभिजितमेवाभिजयति दशप्रं भवति दशच्चं भवति दशा अक्षरा विराट् विराजेमौ लोकौ विधृता वनयोर्लोकयोर्विधृत्याम् अधो दशा अक्षरा विराडन्नं विराट् विराज्येवान्नाद्ये प्रतितिष्ठत्यस दिववा अन्तरिक्षमन्तरिक्षं मिवाग्निध्रमाग्निध्रे ॐ नमो भगवते रुद्राय आशुस्सुषाणो अप्रतिरधं कवचायहम् प्रतिपूरुषमेककपाला निर्वपत्येकमतिरिक्तय्यावन्तो गृह्यास्मस्तेभ्यः कमकरं पशूनागुं शर्माचि शर्म यजमानस्य शर्म मे यच्चैक एव रुद्रो न द्वितीया यतस्थ आकुस्ते रुद्रपशुस्तञ्जुषत्वेषते रुद्रभागस्सहस्रस्राम्भिकया तञ्जुजश्वभेषजङ्गवेश्वाय पुरुषाय भेषजमधो अस्मभ्यं भेषजगुं सुभेषजै यदा सते सुगं मेषाय मेष्या अव आम्बरुद्रमदिमह्यवदेवं त्र्यम्बकं यदा न श्रेयसकरद्यदानो वश्यसकरद्यदानः पशुमतकरद्यदानो व्यवसाय यातु त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् एष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो ते ह्यवततधन्वापि नाकहस्तकृत्तिवासाः प्रतिपूरुषमेककपाला निर्वपतिं जाता एव प्रजा रुद्रान् निर्वधयते एकमतिरिक्तं जनिष्यमाणा एव प्रजा रुद्रान् निर्वधयते एककपाला भवन्ति एकधैव रुद्रं निर्वधयते नाभिघारयति यदभिघारयेतु अन्तरवचारिणगुं रुद्रं कुर्यात् एकोल्मुखेन यन्ति तद्धि रुद्रस्य भागधेयम् इमान् दिशयन्ति एषा वै रुद्रस्य दिको स्वायामेव दिशि रुद्रं निर्वदयते रुद्रो वा अपसुकाया आहुत्यै नातिष्ठताम् असौ ते पशुरिति निर्दिशेद्भ्यन्दिश्यात् यमेव द्वेष्ठीं तमस्मै पशुन्निर्दिशति यदि न दिश्यात् आकुस्ते पशुरिति ब्रूयात् न ग्राम्यान् पशून् हिनस्ति नारण्यानु चतुष्पदे जुहोति एष वा अग्निना षड्भीषो नाम अग्निवत्येव जुहूति मध्यमेन पर्णेन जुहूति सृग्वेषाम् अधो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रं निर्वधयते एष ते रुद्रभागः सहस्रस्राम्बिकयेत्याह शरद्वा अस्याम्बिका स्वसां तया वा एष हिनस्तिं यगुं हिनस्तिं तयैवैनगुं सहशमयतिं भेषजङ्गवयित्याहां यावन्त एव ग्राम्या पशवः तेभ्यो भेषजं करोतिम् अव आम्बरुद्रमतिमहीत्याहाम् आशिषमेवैतामासास्ते त्र्यम्बकैयजामह इत्याहाम् मृत्योर्मुक्षीयमामृतादिति वा वै तदाहाम् उत्किरन्तीं भगस्य लीप्सन्ते मूते कृत्वा सजन्तीं यदा जनय्यते वसङ्करोतिं तादृगेव ततो एष ते रुद्रभाग इत्याह निरवत्यैम् अप्रतीक्षमायन्तीम् अवः परिषिञ्चतीं रुद्रस्यान्तरहित्यैं प्रभायेते एस्मान् लोकाच्यवन्ते ये त्र्यम्बकैश्चरन्तीम् आदित्यं चरुं पुनरेत्य निर्वपतिं यं वा अदितिः अस्यामेव प्रतितिष्ठन्तीम् ॐ नमो भगवते रुद्राय प्रतिपूरुषं बिभ्राडिति नेत्रत्रयाय वौषट्
त्वमग्ने रुद्रो असुरो महो दिवस्त्वगुं सिद्धो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्यासि सङ्गयस्त्वं पूषा विदतपासि नुत्मनाम् आवो राजानमध्वरस्य रुद्रगुं होतारगुं सत्ययजुगुं रोदस्योः अग्निं पुरातनयुत्नो रचित्ताद्धिरन्यरूपमवसे कृणुध्वम् अग्निर्होतानि ससादाय जीयानुपस्थे मातुः सुरबाहुलोके युवा कविपुरनिष्ठरुता वा दत्ता कृष्णेनामुतमध्ययुद्धः साध्वीमकर्देववीतिन्नो अद्य यज्ञस्य जिह्वामविदामगुह्याम् स आयुराघासुरभिर्वसानो भद्रामकर्देवहूतिन्नो अध्याम् अक्रन्ददग्निस्तनयन्निवद्योः क्षामारेरिहद्वीरुदः समञ्जन्नं सद्यो जज्ञानो विहीमिद्धो अख्यदा रोदसी भानुना भात्यन्तः त्वे वसूनि पूर्वणीकहोतर्दोषावस्तोरेरिरे यज्ञिया सह क्षामेव विश्वा भुवनानि यस्मिन् सगुं सौभगानि ददरे पावके तुभ्यन्ता अङ्गिरस्तमविश्वा सुक्षितय पृथक् अग्ने कामाय ये मिरे अस्यामतङ्काममग्ने तवोत्यस्यामरयुगुं रयुवः सवीरं रयुवः सुवीरम् अस्यामवाजमभिवाजयन्तोऽस्यामद्युम्नमजराजरन्ते श्रेष्ठैर्यविष्टभारताग्नेऽद्युमन्तमाभरां वसो पुरुस्पृहगुं रयिं सस्वितानस्तन्यतो रोचनस्था अजरेभिर्नानदद्धिर्यविष्ठः यः पावकः पुरुतमः पुरूणि पृदून्यग्निरनुयाति बर्वन्नो आयुष्टे विश्वतो दधयमग्निर्वरेण्यः पुनस्ते प्राण आयति परायक्ष्मगुं सुवामिते आयुर्दा अग्ने हविषोजुषानो घृतप्रतीको घृतयो निरेधिं घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षितादिमं तस्मै ते प्रतिहर्यतो जातवेदे तस्मै ते प्रतिहर्यते जातवेदो विशर्षणे अग्ने जनामि सुष्ठितिं दिवस्परिप्रदमं जज्ञे अग्निरस्मद्वितीयं परिजातवेदाः तृतीयमप्सु नृमणा अजस्रमिन्दानयेनञ्जरते स्वादीः तृतीयमप्सृमणा अजस्रमिन्दानयेनञ्जरते स्वादीः शुचिप्पावकवन्द्योऽग्ने बृहद्विरोचसे त्वङ्घृतेभिराहुतः दृशानो रुक्मवृव्यावद्यौ दुर्दर्शमायुश्रिये रुचानः अग्निरमृतो अभवद्वयोभिर्यदेनन्द्यौरयनयः सुरेताः आयदिशे नृपतिं तेज आनुः सुचिरेतो निषिक्तं द्यौरभीके अग्निस्यद्दमणवद्यै युवानग्स्वाधियञ्जनयः सोदयच्चां स तेजीयसा मनसा त्वोतवुत शिक्षस्वपत्यस्य शिक्षोः अग्नेरायो नृतमस्य प्रभूतौ भूयामते सुष्ठुतयश्च वस्वः अग्ने सहन्तमामरद्युम्नस्य प्रासहारयिं विश्वायच्छर्षणीरभ्यासा वाजेषु सा सहतु तमग्ने पृतना सहुगुं रयुगुं सहस्व आभरां त्वगुंसि सद्यो त्वगुं हि सत्यो अद्भुतो दाता वाजस्य गोमतः वक्षान्नाय वशान्नाय सोमपृष्ठाय वेदसे सोमैर्विधेयमाग्नये वद्माहि सूनो अस्यद्मसद्वा चक्रे अग्निर्जनुषाज्यमान्नं सत्वन्नवोर्जसनवोर्जन्दाराजेवजेरवृक्षेक्षेष्यन्तः अग्न आयोगुंसि पवस आसुवोर्जविसञ्चनः आरे भादस्वदुच्छुणाम् अग्ने पवस्वस्वप अस्मे वच्छस्सु वीर्यं ददत्पोषगुं रयिं मयीम् अग्ने पावकरोचिषा मन्द्रया देवजिह्वयाम् आदेवान् वक्षियक्षिषां स नः पावकदीदिवोऽग्ने देवागुम् इहावहाम् उपयज्ञगुं हविश्चनः अग्निः शुचिव्रततमः शुचिर्विप्रः शुचिःकविः शुचिरोचत आहुतः उदग्ने शुचयस्तव शुक्राभ्राजन्त ईरते
तव ज्योतिगुष्यच्चयः त्वमग्ने रुद्रो असुरो महो दिवः त्वगुं सद्दो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्यासि सङ्गयः त्वं पूषा विदतः पाशिनुत्मना देवा देवेषु श्रयध्वं प्रथमा द्वितीयेषु श्रयध्वं द्वितीयास्तृतीयेषु श्रयध्वं तृतीयाश्चतुर्देषु श्रयध्वं चतुर्दाः पञ्चमेषु श्रयध्वं पञ्चमाः षष्ठेषु श्रयध्वं षष्ठाः सप्तमेषु श्रयध्वं सप्तमा अष्टमेषु श्रयध्वं अष्टमा नवमेषु श्रयध्वं नवमा दशमेषु श्रयध्वं दशमा एकादशेषु श्रयध्वं एकादशा द्वादशेषु श्रयध्वं द्वादशास्त्रयोदशेषु श्रयध्वं त्रयोदशाश्चतुर्दशेषु श्रयध्वं चतुर्दशा पञ्चदशेषु श्रयध्वं पञ्चदशा षोडशेषु श्रयध्वं षोडशा सप्तदशेषु श्रयध्वं सप्तदशा अष्टादशेषु श्रयध्वं अष्टादशा एकान्नविगुंसेषु श्रयध्वं एकान्नविगुंसा विगुंसेषु श्रयध्वं विगुंसा एकविगुंसेषु श्रयध्वं एकविगुंसा द्वाविगुंसेषु श्रयध्वं द्वाविगुंसास्त्रयो विगुंसेषु श्रयध्वं त्रयोविगुंसाश्चतुर्विगुंसेषु श्रयध्वं चतुर्विगुंसा पञ्चविगुंसेषु श्रयध्वं पञ्चविगुंसा षड्विगुंसेषु श्रयध्वं षड्विगुंसा सप्तविगुंसेषु श्रयध्वं सप्तविगुंसा अष्टाविगुंसेषु श्रयध्वं अष्टाविगुंसा एकान्नत्रिगुंसेषु श्रयध्वं एकान्नत्रिगुंसास्त्रिगुंसेषु श्रयध्वं त्रिगुंसा एकत्रिगुंसेषु श्रयध्वं एकत्रिगुंसा द्वात्रिगुंसेषु श्रयध्वं द्वात्रिगुंसास्त्रयस्त्रिगुंसेषु श्रयध्वं देवास्त्रिरेकादशास्त्रिस्त्रयस्त्रिगुंसाः उत्तरे भवताम् उत्तरवर्त्मानवत्तरसत्त्वाणः यत्काम इदं जुहूमि तन्मे समृध्यतां वयग्स्यामपतयोरयीनाम् ॐ भूर्भुवस्वः स्वाहा ॐ नमो भगवते रुद्राय त्वमग्ने शतरुद्रेयम् इति अस्त्राय पटो ॐ भूर्भुवस्वरोमिति दिग्बन्धः ॐ हगुंसुषिषन्तम् ॐ हगुंसुषिषद्वसुरन्तरिक्षसद्धोता वेदिशदतिधुर्धुरो न सतो नु सद्वरसदृतसब्जोमसदब्जा गोजारुतजा अद्रिजारुतं बृहतो प्रतद्विष्णुस्तवते वीर्यायां मृगो न भीमः कुचरो गिरिष्ठाः यस्योरुषस्त्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वां त्रयम्बकैयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात् तत्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वदातमं तुरम्भगस्य धीमहि विष्णुर्योनिं कल्पयतु त्वष्टारूपाणि पिगुंसतु आशिञ्चतु प्रजापतिः धाता गर्भं दधातु ते ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातपतिरेक आसीत् सदा धारपृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेमाम् उरसा नमः ॐ यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेमाम् शिरसा नमः ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुसो वेन आवह सबुध्निया वपमा अस्य विष्टाः शतश्च योनिमशतश्च विवह दृष्ट्या नमः ॐ महिध्यौ पृथिवी च न इमै यज्ञं मिमिक्षतां पिपृतान्नो भरीमभिः मनसा नमः ॐ उपस्वासय पृथिवीमुतध्यां पुरुत्रा ते मनुतां विष्टितं जगतो सदुन्धुभे सजूरिन्द्रेण देवैर्दूराद्धवीयो अपसेदशत्रूणो वचसा नमः अग्नेनय सुपधाराये अस्मान् विश्वानि देववयुनानि विद्वान्
योऽद्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नमभुक्तिं विधेम पद्भ्यान्नमः ॐ याते अग्ने रुद्रयातनोस्तयानः पाहि तस्यास्ते स्वाहा याते अग्ने यासया रजासया हरासया तनूर्वर्षिष्ठा गह्वरेष्टोग्रं वचो अपावधीं त्वेषं वचो अपावदेगुं स्वाहा कराभ्या नमः ॐ इमै यमप्रस्तरमाहि सीधाङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्रा आकविशस्तावहन्त्वेना राजन् हविषा मादयस्वां करणाभ्या नमः वरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां करणाभ्यां प्रणामोऽष्टाङ्गमुच्यते ॐ शान्तिः शान्तिः शान्तिः।